अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। राजधान्यां दिल्ल्याम् अद्य प्रभृति आयोज्यते द्विदिवसीयं राष्ट्रिय सुरक्षा रणनीति सम्मेलनं। गृहसहकारिता मन्त्री अमित शाहः कुर्यात् सम्मेलने सहभागिताम्। झारखंड छात्रांदोलन मध्ये झारखंड लोकसेवायोगे अनियमितताः आलक्ष्य अद्य शीर्षन्यायालये समाचरितं स्यात् वादश्रवणम्। याचिकाकर्तारः कुर्वन्ति केन्द्रीयान्वीक्षणाभिकरणपरम् अन्वीक्षणाभियानम्। एकं देशम् एकं निर्वाचनम् इत्येतदर्थं संघटितायाः संयुक्त संसदीय समितेः मन्त्रणा अद्य संसद भवन परिसरे समाचरितः स्यात् विचारः। भारतीयः विख्यातः क्रीडकः प्रणेश एम इत्येषः विजितवान् कनिज्मा ओपन शतरंज इत्येतां चतुरंग प्रतियोगिताम्। नवक्रमस्य अनन्तरं सप्ताङ्केन समं प्राप्तवान् शीर्षं स्थानम् असौ। गिनी इत्येतस्य राजधान्यां लैंडफिल इत्यत्र भूस्खलनं भूयोऽपि 30 जनाः मृताः। रात्रौ सञ्जातेन वृष्टिकारणेन तत्र जाता महती जनधन क्षतिः। वार्ताः साम्प्रतं विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी भारतस्य अन्तरिक्षक्षेत्रे निजीक्षेत्रस्य वर्धमानां भूमिकां श्लाघितवान्। असौ उक्तवान् यत् प्रशासनस्य स्थिरनीतीनां कारणात् उद्यमिषु निवेशकेषु च विश्वासः प्रवर्धितः अस्ति। अन्तरिक्षक्षेत्रस्य नवोन्मेषी स्वभावाः उद्यमिनः मुख्यकार्यपालकाधिकारिणः च अन्तरिक्षसम्बद्धानां योजनानां विषये प्रधानमन्त्रिणम् अवबोधितवन्तः। तत्र हि प्रधानमन्त्री मोदी अवदत् यत् भारतस्य प्रतिभा, न्यूनव्ययान्विता कार्यसम्पादनक्षमता अथ क्षतिस्वीकृतिसामर्थ्यं च भारतं वैश्विकान्तरिक्षशक्तिरूपेण प्रतिष्ठाम् आप्तुं शक्नोति इति। स्पेस इंडस्ट्री ओपन होने के बाद हमने एक बहुत अच्छी सी ट्रेंड देखी है। हमारे जितने सिटीजन्स यूएस और यूरोप में वे वापस आके हमारे साथ काम करना चाह रहे हैं। बहुत लोगों को हमें जोड़ना है और जैसा मेहता ने कहा कि भी अब विदेश से लोग गए हुए वापस आ रहे हैं, मैं समझता हूं कि हमें ऐसा एक ऑरा खड़ा कर देना चाहिए कि इस फील्ड में दुनिया भर के लोगों को एक जिंदगी बनानी है तो हिंदुस्तान जाओ, भारत की कोई स्टार्टअप से जुड़ जाओ, भारत की कोई स्पेस एजेंसी से जुड़ जाओ। मैं पक्का मानता हूं जी, पूरा टैलेंट पूल जो है एक मैग्नेट की तरह आपके कारण हम खींच सकते हैं और वो हमारी एक बहुत बड़ी ताकत बन सकता है। अहमदाबाद नगरे गतदिने राष्ट्रियान्तरिक्ष दिवसः आमानितं गतः। कार्यक्रमे एतस्मिन् केन्द्रीयमन्त्री गजेन्द्र सिंह शेखावतः अथ राज्यस्य मन्त्री अर्जुन मोढवानिया इत्यसौ उपस्थितौ आस्ताम्। कार्यक्रमस्य एतस्य शीर्षकः आसीत् विकसित भारतं प्रति वैश्विकान्तरिक्ष नेतृत्वाय नवाचारः, सहयोगः अथ महत्वाकांक्षा इति। अत्रान्तरे इसरो इत्येतस्य संघटनस्य उपलब्धिषु, अन्तरिक्षपरेषु नवाचारेषु अथ भारतीयोद्योगानां संवर्धमानेषु उपक्रमेषु चर्चा जाता। केन्द्रीयमन्त्री गजेन्द्र सिंह शेखावतः अत्रावधौ कथितवान् यत् अद्य अन्तरिक्षगतः प्रविधिः वैज्ञानिकोपलब्धेः विषयः नास्ति, प्रत्युत राष्ट्रियशक्तेः अथ रणनीतिकक्षमतायाः अपि महत्वपूर्णः आधारः अस्ति इति। प्रसन्नता है कि आज भारत तीसरा नेशनल स्पेस डे यहाँ स्पेस एप्लीकेशन सेंटर अहमदाबाद के तत्वावधान में आयोजित कर रहे हैं। प्राइवेटाइजेशन करके भारत के लिए अपार संभावनाओं का द्वार इसके लिए सृजित किया गया। महान वैज्ञानिकों ने, वैज्ञानिक सपूतों ने उनके अनुभव के आधार पर, उनकी प्रतिभा के आधार पर और उनके परिश्रम के आधार पर जिस तरह का मुकाम भारत ने हासिल किया है, मैं ये मानता हूँ कि आने वाले समय में भारत जो आज एक मजबूत स्थिति में इस क्षेत्र में खड़ा है, आने वाले समय में विश्व का अग्रणी और लीडरशिप स्टेटस को प्राप्त करेगा।
केन्द्रीयः गृहसहकारिता मन्त्री अमितशाहः अद्य नवदिल्ल्याम् आयोज्यमाने राष्ट्रियसुरक्षारणनीतिसम्मेलने सहभागितां कुर्यात्। राष्ट्रियसुरक्षारणनीतिसम्मेलनस्य एतत् नवं संस्करणं हाइब्रिड फॉर्मेट इति रीत्या आयोज्यमानमस्ति, यत्र अधिकारिणः प्रत्यक्षतया अन्तर्जालमाध्यमेन च सहभागितां समाचरिष्यन्ति। द्विदिनात्मके एतस्मिन् सम्मेलने देशस्य सुरक्षाबलानाम् आरक्षिसङ्घटनानां च 850 अपि अधिकम् अधिकारिणः सम्मिलिताः भविष्यन्ति। अत्र सम्मेलने राष्ट्रियसुरक्षासम्बद्धाः विषयाः चर्चिष्यन्ते। एकं राष्ट्रम् एकं निर्वाचनम् इत्येतदभिलक्ष्य संघटितायाः संयुक्तसंसदीयसमितेः महत्त्वपूर्णा मन्त्रणा अद्य संसद्भवनपरिसरे समाचरिता स्यात्। एतस्याः मन्त्रणायाः अध्यक्षतां समितेः अध्यक्षः पीपी चौधरी इत्येषः कुर्यात्। उपवेशने संविधानस्य 29+100 संशोधनविधेयकेन 24+200 अथ केन्द्रशासितप्रदेशस्य विधि संशोधनविधेयकेन सम्बद्धानां विभिन्नानां पक्षाणां विशेषज्ञानां च विचाराः चर्चिष्यन्ते। एतदनु समितेः सदस्याः दिल्ल्याः पद्मपुरस्कारविजेतृभिः समं चर्चां करिष्यन्ति। अवधेयं यत् समितिः एकं राष्ट्रम् एकं निर्वाचनम् इति अभिलक्ष्य उपस्थापितस्य प्रस्तावस्य संवैधानिक विधिगतेषु विषयेषु विभिन्नानां राजनीतिकदलानां विशेषज्ञानां च परामर्शान् स्वीकरोति। झारखण्ड राज्यस्य प्रवेशपरीक्षासु जातानां कथितानियमिततानां प्रसङ्गम् आधृत्य अद्य सर्वोच्चन्यायालये वादश्रवणं भवेत्। अवधातव्यमस्ति यत् झारखण्ड संयुक्त सिविल सेवायाः प्रारम्भिक परीक्षायां कथित भ्रष्टाचारस्य अन्वेषणं केन्द्रीयान्वेषणाभिकरणं कुर्यात् इत्येतस्यां याचिकायाम् अद्य सर्वोच्चन्यायालये वादश्रवणं भवेत्। प्रधानन्यायाधीशस्य सूर्यकान्तस्य, न्यायमूर्तेः जॉय माल्या बागची इत्येतस्य अथ न्यायमूर्तिपदासीनायाः बी मोहना इत्येतस्याः संयुक्तपीठस्य समक्षं प्रकरणस्य वादश्रवणं जायेत। प्रख्यापितायां याचिकायां लोकसेवकानाम् अथ तत्सम्बद्धाभिकरणानां भूमिकायां प्रश्नचिह्नं ख्यापितमस्ति। वाराणसी नगरे आयोजिते FHRAI इत्येतस्य 56तमे वार्षिक समारोहे केन्द्रीय पर्यटन संस्कृति मंत्री गजेन्द्र सिंह शेखावतः भारतस्य पर्यटन क्षेत्रे संवर्धमानानाम् अवसराणाम् अथ सुविधोद्योग सम्बद्धानां क्षेत्राणां भूमिकां सविशेषं प्रतिपादितवान्। असौ उक्तवान् यत् भारतस्य सांस्कृतिक विविधता, सुदृढाधारभूत संरचना, परिवर्तनार्थव्यवस्था पर्यटनं नवोत्कर्षतां प्रापयितुं क्षमतां सन्धत्ते। भारत मॉरिशस देशाभ्याम् ऊर्जा क्षेत्रे स्वीय सम्बन्धानां सुदृढीकरण दिशि पदक्रमाः उत्थाप्यन्ते। केन्द्रीय पेट्रोलियम मन्त्री हरदीप सिंह पुरी इत्येषः पोर्ट लुई इत्यत्र मॉरिशस देशस्य प्रधानमन्त्रिणं नवीन चन्द्र राम गुलाम इत्येतं मिलितवान्। नेतृद्वयेन ऊर्जा, सुरक्षा, स्वच्छोर्जा दिशि वर्धमानेषु विषयेषु विचारः कृतः। अत्रान्तरे महत्त्वपूर्णं सन्धिपत्रद्वयमपि हस्ताक्षरितं गतम्। पर्यावरण, वन, जलवायु परिवर्तन मंत्री भूपेन्द्र यादवः गतदिने मंगोलिया देशस्य राजधानीं उलानबटार इत्यत्र प्राप्तवान्। तत्र भूपेन्द्र यादवः UNCCD इत्येतस्य 17 कॉन्फ्रेंस ऑफ पार्टीज अर्थात् COP17 इत्यत्र सम्मेलने सहभागितां कुर्यात्। केन्द्रीय मन्त्री उक्तविषयं संविभाजयन् सामाजिके सञ्जालपटले लिखितवान् यत् आगामि कतिपयदिनेषु विभिन्नेषु मञ्चेषु भारतस्य पक्षम् उपस्थापयिष्यामि। मुख्य निर्वाचनायुक्तस्य ज्ञानेशकुमारस्य नेतृत्वे एकं प्रतिनिधिमण्डलम् अद्य उत्तरप्रदेशं गच्छति। अत्रान्तरे तत्र निर्वाचनप्रक्रियायाः सुदृढीकरणाय, निर्वाचनसम्बद्धायाः साक्षरतायाः संवर्धनाय बलं प्रदास्यते। एतत् प्रतिनिधिमण्डलं तत्र राज्यमतदानकेन्द्रस्तरीयैः अधिकारिभिः समं संवादमपि कुर्यात्। भाजपा इत्येतस्य दलस्य केन्द्रीय कार्यालये ह्यः दलीय राष्ट्रिय पदाधिकारिणां महत्त्वपूर्णम् उपवेशनम् अभवत्।
दलस्य राष्ट्रीय अध्यक्षः नितिन नबीनः अन्ये च वरिष्ठनेतारः एतस्मिन् उपवेशने समुपस्थिताः आसन्। अत्र सेवा संकल्प कार्यक्रमेण सह संघटनसम्बद्धाः अन्ये अपि महत्त्वपूर्णाः विषयाः चर्चिताः जाताः। एतस्य उपवेशनस्य अनन्तरं भाजपा इत्येतस्य दलस्य नेत्री स्मृतिः ईरानी महिलारक्षणविषये कांग्रेस दलस्य भर्त्सनां कृतवती। गिनी देशस्य राजधान्यां कोनाक्री नगरे रविवासरे रात्रौ सञ्जातेन वृष्टिकारणेन महती जनधनक्षतिः तत्र जाता। तावत् एतस्यां घटनायां साम्प्रतं यावत् 30 संख्याकानां जनानां मृत्युः अभवत्। अपरत्र 22 संख्याकाः जनाः व्रणिताः जाताः। तत्र हि जनानाम् अन्वेषणार्थं घटनास्थले साहाय्योद्धारकार्याणि सजवं विधीयमानानि सन्ति। भारतीयः विख्यातः क्रीडकः प्रणेश एम इत्येषः कनित्सा ओपन शतरंज इत्येतां चतुरङ्गप्रतियोगितां विजितवान्। असौ 9 क्रमस्य अनन्तरं 7 अङ्केन समं शीर्षस्थानं प्राप्तवान्। देववाण्याः संस्कृतभाषायाः प्रचारप्रसारार्थं तत्संरक्षणसंवर्धनार्थं किं वा भारतीयज्ञानपरम्परायाः जनजागरणार्थं च ऐषमः संस्कृतसप्ताहमहोत्सवस्य भव्यः समारम्भः ह्यः नवदिल्ल्यां संस्कृतशोभायात्रया सह जातः। दिल्ली प्रशासनस्य कला संस्कृति भाषा विभागस्य दिल्ली संस्कृताकादम्याः अथ संस्कृतभारत्याः च संयुक्ततत्त्वावधाने आयोजितायां ह्यस्तन्यां शोभायात्रायां शताधिकाः संस्कृतप्रेमिणः, छात्राः, शिक्षकाः, विद्वांसः, युवजनाः च सोत्साहं भागं गृहीतवन्तः। धातव्यमस्ति यत् संस्कृतभारत्याः केन्द्रीयकार्यालयात् प्रणवः इत्यस्मात् अपराह्णे 3 वादने शोभायात्रा एषा प्रारब्धा अभवत्। ततः राजीव चौक इत्यत्र सम्प्राप्य प्रतिभागिनः समवेतस्वरेण संस्कृतोद्घोषम् अकुर्वन्। शोभायात्रा एषा यदा राजीव चौक इत्याख्यस्य मेट्रो स्थानकस्य 6ठ द्वारं प्राप्तवती तदा तत्र शताधिकजनानां समुपस्थित्यां विशिष्टा सभा अपि आयोजिता अभवत्। एतस्यां सभायां वक्तारः संस्कृतभाषायाः आधुनिकसमाजे उपयोगितायाः विषये विशिष्य विचारान् प्रस्तुतवन्तः। एतेन सहैव एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।